शङ्करकृता नरसिंहस्तुति। शङ्कर उवाच। नमस्तेऽस्तु जगन्नाथ नरसिंह वपुर्धर दैत्यनाथा सृजापूरणखशुक्तिराजित ततः सकल संलग्न हेम पिङ्गल विग्रह नतोऽस्मि पद्मनाभ त्वां सुरशक्रधुर्धर। कल्पान्ताम्भोदनिर्घोष सूर्यकोटि सम्प्रभ सहस्रयमा संक्रोध सहस्रेन्द्र पराक्रम सहस्रधनदस्फीत् सहस्रवरुणात्मक सहस्रकालरचित सहस्रनियतेन्द्रिय सहस्रभूर्महाधैर्य सहस्रानन्तमूर्तिम सहस्रचन्द्र प्रतिम सहस्रग्रह विक्रम सहस्ररुद्र तेजस्क सहस्र ब्रह्म संस्तुत सहस्रबाहुवेगोग्र सहस्रास्य निरीक्षण सहस्रयन्तमम्फन सहस्रवधमो अन्धकस्य विनाशाय या सृष्टा मातरो मया अनादृत्य तु मद्वाक्यं भक्षयन्त्युद्यताः प्रजा कृत्वा ताश्चनाशक्तोऽहं संहर्तुं पराजितः स्वयं कृत्वा कथं तासां विनाशमभिकारे। नमस्तेऽस्तु जगन्नाथ नरसिंह वपुर्धर दैत्यनाथा सृजापूरणखशुक्तिराजित ततः सकल संलग्न हेम पिङ्गल विग्रह नतोऽस्मि पद्मनाभ त्वां सुरशक्रधुर्धर। कल्पान्ताम्भोदनिर्घोष सूर्यकोटि सम्प्रभ सहस्रयमा संक्रोध सहस्रेन्द्र पराक्रम सहस्रधनदस्फीत् सहस्रवरुणात्मक सहस्रकालरचित सहस्रनियतेन्द्रिय सहस्रभूर्महाधैर्य सहस्रानन्तमूर्तिम सहस्रचन्द्र प्रतिम सहस्रग्रह विक्रम सहस्ररुद्र तेजस्क सहस्र ब्रह्म संस्तुत सहस्रबाहुवेगोग्र सहस्रास्य निरीक्षण सहस्रयन्तम्फन सहस्रवधमोचन अन्धकस्य विनाशाय या सृष्टा मातरो मया अनादृत्य तु मद्वाक्यं भक्षयन्त्युद्यता प्रजा कृत्वा ताश्चनाशक्तोऽहं संहर्तुं पराजित स्वयं कृत्वा कथं तासां विनाशमभिकारये। नमस्ते अस्तु जगन्नाथ नरसिंह पुरधर दैत्यनाथा सृजापूरणखशुक्तिविराजित ततः सकल संलग्न हेम पिङ्गल विग्रह नतोऽस्मि पद्मनाभ त्वां सुरशक्रधुर्धर। कल्पान्ताम्भोदनिर्घोष सूर्यकोटि सम्प्रभ सहस्रयमा संक्रोध सहस्रेन्द्र पराक्रम सहस्रधनादस्फीत् सहस्रवरुणात्मक सहस्रकालरचित सहस्रनियतेन्द्रिय सहस्रभूर्महाधैर्य सहस्रानन्तमूर्तिम सहस्रचन्द्र प्रतिम सहस्रग्रह विक्रम सहस्ररुद्र तेजस्क सहस्र ब्रह्म संस्तुत सहस्रबाहुवेगोग्र सहस्रास्य निरीक्षण सहस्रयन्तमन सहस्रवधमोचन अन्धकस्य विनाशाय या सृष्टा मातरो मया अनादृत्य तु मद्वाक्यं भक्षयन्त्युद्यताः प्रजा कृत्वा ताश्चनाशक्तोऽहं संहर्तुं पराजितः स्वयं कृत्वा कथं तासां विनाशमभिकारे। इति मत्स्यपुराणे कोनास्यधिकशततमाध्यायान्तर्गता शङ्करकृता नरसिंहस्तुति समाप्ता।